श्रीकुमारी स्तोत्रम्। जगत्पूज्ये जगद्वन्द्ये सर्वशक्ति स्वरूपिणी पूजां गृहाण कौमारी जगन्मातर्नमोऽस्तुते। त्रिपुरां त्रिगुणाधारां त्रिवर्गज्ञानरूपिणीं त्रैलोक्यवन्दितां देवीं त्रिमूर्तिं पूजयाम्यहम्। कलात्मिकां कलातीतां कारुण्याहृदयां शिवां कल्याणजननीं देवीं कल्याणीं पूजयाम्यहम्। अणिमादिगुणाधराम् अकाराध्यक्षरात्मिकाम् अनन्तशक्तिकां लक्ष्मीं रोहिणीं पूजयाम्यहम्। कामचारीं शुभां कान्तां कालचक्रस्वरूपिणीं कामदां करुणोदारां कालिकां पूजयाम्यहम्। चण्डवीरां चण्डमायां चण्डमुण्डप्रभञ्जिनीं पूजयामि सदा देवीं चण्डिकां चण्डविक्रमां। सदानन्दकरीं शान्तां सर्वदेव नमस्कृतां सर्वभूतात्मिकां लक्ष्मीं शाम्भवीं पूजयाम्यहम्। दुर्गमे दुस्तरे कार्ये भवदुःखविनाशिनीं पूजयामि सदा भक्त्या दुर्गां दुर्गार्तिनाशिनीं। सुन्दरीं स्वर्णवर्णाभां सुखसौभाग्यदायिनीं सुभद्राजननीं देवीं सुभद्रां पूजयाम्यहम्। इति श्रीकुमारी स्तोत्रम्।